तथा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द दशकम् 85 जरासन्धवतमुं शिशुबालवतं तथो मगधभूपृथा चिरनिरोध संक्लेशितं सदाष्टकयुधायुध त्रिधयमीश भूमिपृथाम् अनाथशरणायते कमपि पूरुषं प्राहिणोत् अयाचत समागत क्षपणमेव किं भूयसा ततो मगधभूपृथा चिरनिरोधसंक्लेशितं सदाष्टकयुधायुध त्रिधयमीश भूमिपृथाम् अनाथशरणायते कमपि पूरुषं प्राहिणोत् अयाचत समागत क्षपणमेव किं भूयसा इयासुरभिमागतं तदनु नारदोधीरिदात् युधिष्ठिरमघोत्य मा उपयकार्यपर्याकुलः विहृतजयनोत्वरात् उपय सिद्धिरित्युत्तवे ससंसुषि निजैः समं पुरमिहेत यौधिष्ठिरीम् इयासुरपिमाघतं तथनु नारदोधीरिदात् युधिष्ठिरमघोत्यमा उपयकार्यपर्याकुलः विहृतजयिनोत्वरात् उपयसिद्धिरित्युत्तवे ससंसुषि निजैः समं पुरमिहेत यौधिष्ठिरीम् अशेषतयितायुधे त्वयि समागते धर्मजो विजित्य सहजैर्महीं भवतभाङ्गसंवर्तितैः श्रियं निरुपमां वहन् अहह भक्तदासायितं भवन्तमयि मागते प्रहितवान् सभीमार्जुनम् अशेषदयितायुधे त्वयि समागते धर्मजो विजित्य सहजैर्महीं भवतपाङ्गसंवर्तितैः श्रियं निरुपमां वहन् अहह भक्तदासायितं भवन्तमयि मागते प्रहितवान् स भीमार्जुनम् गिरिव्रजपुरं गताः तदनु देवयूयं त्रयो ययाच समरोत्सवं द्विजमिषेण तम् आगतम् अपूर्णसुकृतं त्वमुं पवनजेन सङ्क्रामयन्
निरीक्ष्य सह जिष्णुना त्वमपि राजयुत्वा स्थितः गिरिव्रजपुरं गताः तदनुदेव यूयं त्रयो यया च समरोत्सवं द्विजमिषेण धम्मागतम् अपूर्णसुकृतं त्वमुं पवनजेन सङ्क्रामयन् निरीक्ष्य सह जिष्णुना त्वमपि राजयुत्वा स्थितः अशान्तसमरोततं विटपपाड नासं यया निभात्य जरससुतं पवनजेन निष्पाटितं विमुच्य नृपतीन्मुथा समनुगृह्य भक्तिं परां तिथेषित कतस्पृहा अभि च धर्मगुप्त्यै भुवः अशान्तसमरोत्ततं विटपपाडनासं यया निभात्य जरससुतं भवनजेन निष्पाटितं विमुच्य नृपतीन्मुथा समनुगृह्य भक्तिं परां तिथेषितकतस्पृहान् अपि च धर्मगुप्त्यै भुवः प्रचक्रुषि युधिष्ठिरे तदनु राजसूयात्वरं प्रसन्नपृथकीभवत् सकलराजकव्याकुलं त्वमप्ययि जगत्पते द्विजपथावने जातिकं चकर्त किमुघत्यते नृपवरस्य भाग्योन्नतिः प्रचक्रुषि युधिष्ठिरे तदनु राजसूयात्वरं प्रसन्नपृथकीभवत् सकलराजकव्याकुलं त्वमप्ययि जगत्पदे द्विजपथावने जातिकं चकर्त किमुघत्यते नृपवरस्य भाग्योन्नतिः ततः श्रवणकर्मणि प्रवरमग्र्यभूजाविधिं विचार्य सकदेव वाकनुकदः सधर्मात्मजः व्यदत्त भवते मुथा सदसि विश्वभूतात्मने तथा ससुरमानुषं भुवनमेव तृप्तिं ततो ततः श्रवणकर्मणि प्रवरमग्र्यभूजाविधिं विचार्य सकदेव वा कनुगदः सधर्मात्मजः व्यदत्त भवते मुता सदसि विश्वभूतात्मने तथा ससुरमानुषं भुवनमेव तृप्तिं ततः सपदि चेदिपो मुनिनृपेषु दिष्टस्वगो सपाजयति गोचट पशुपधुर्दुरूढं वटुं इति त्वयि सदुर्वचो विततिमुत्वमन्नासनात् उधा पततु तायुधः समपतन्नमुं पाण्डवाः
ततः सपदि चेतिपो मुनिनृपेषु दिष्टत्स्वहो सभाजयति को जट पशुपदुर्दुरूटं वटुम् इति त्वयि सधुर्वचो विदतिमुद्वमन्नासनात् उधापददुधायुत समपतन्नमुं पाण्डवाः निवार्य निजभक्षकाः अपि मुखस्य विद्वेषिणः त्वमेव जगृषे शिरो धनुजधारिणा स्वारिणा जनुस्त्रिदयलब्धया सददचिन्तया शुद्धधीः त्वया सपरमेकथाम् अधृतयोगिनां दुर्लभां निवार्य निजभक्षकाः अपि मुखस्य विद्वेषिणः त्वमेव जगृषे शिरो धनुजधारिणा स्वारिणां जनुस्त्रिदयलब्धया सततचिन्तया शुद्धधीः त्वया सपरमेकथाम् अधृतयोगिनां दुर्लभाम् ततः सुमहिते त्वया क्रतुवरे निरूढे जनो ययौ जयति धर्मजो जयति कृष्ण इध्यालपन् कलः सदुसु योतनो तुदमना स्वत्नश्रिया मयार्पितसपामुखे स्थलजलप्रमादप्रमीत् ततः सुमहिते त्वया क्रतुवरे निरूढे जनो ययौ जयति धर्मजो जयति कृष्ण इध्यालपन् कलः सदुसु योतनो तुदमना स्वत्नश्रिया मयार्पितसपामुखे स्थलजलप्रमादप्रमीत् तथा हसितमुत्थितं त्रिपतनन्दना भीमयोः अभाङ्गकलया विभो किमपि तावदुजृम्भयन् धरापरनिराकृतौ सपति नाम बीजं बबन् जनार्दनमरुत्पुरी निलय पाहि मामया तथा हसितमुत्थितं त्रिपतनन्दना भीमयोः अभाङ्गकलया विभो किमपि धावदुजृम्भयन् धरापरनिराकृतौ सपति नाम बीजं बबन् जनार्दनमरुत्पुरी निलय पाहि मामयात् श्रीहरये नमः।